तो आचार्य जी, आज आप हमें सिंध कुंज का अस्तित्व बताएंगे। तो आज हम श्रोतागण इस चीज़ के लिए बहुत बेचलित हैं कि आप हमें इस बारे में बताएं थोड़ा सा लाइन और फिर आप शुरू करें। कुंजिका स्तोत्र का उपदेश जो है ना शिव जी पार्वती जी को जो है ना सुनाते हैं। कुंजिका स्तोत्र की महिमा अपरंपार है। कहा गया कि सिद्ध कुंजिका स्तोत्र का पाठ अगर आप करते हैं तो दुर्गा सप्तशती के पूरे पाठ का फल आपको मिल जाता है। जितने भी अध्याय है या जो भी अर्गला स्तोत्र है, कीलकम है, सारे का फल जो है ना आपको मिल जाएगा सिर्फ सिद्ध कुंजिका स्तोत्र पाठ करने से। तो श्री गणेश करता हूँ मैं सिद्ध कुंजिका स्तोत्र से। शिव वाच शृणु देवी प्रवक्ष्यामि कुंजिका स्तोत्रमुत्तमम् येन मंत्र प्रभावेन चंडी जापहसु भवेत् न कवचं नार्गला स्तोत्रं कीलकं न रहस्यकं न सूक्तं नापध्यानं च न न्यासो न च वार्चनम् कुंजिका पाठ मात्रेण दुर्गा पाठ फलं लभेत् अति गुह्यतरं देवी देवनामपि दुर्लभम् गोपनीयं प्रयत्नेन स्वयोनिरेव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धेत् कुंजिका स्तोत्रमुत्तमम्। अथ मंत्र ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लुं हुं क्लीं जुं सा ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दनी नमः कैटवहारिण्यै नमस्ते महिषार्दनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाय ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे च भयदा नित्यं नमस्ते मंत्ररूपणे। धां धीं धुं दुजटे पत्नी वां विं वुं वाग्देश्वरी क्रां क्रीं क्रूं कालिका देवी शां सिं सुं मे शुभं कुरु। हुं हुं रूपिण्यै जं जं जम्बनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं सं विं दुं ऐं मिं हं छं जाग्रं त्रोटे त्रोटे दीप्तं कुरु कुरु स्वाहा। पां पिं पुं पार्वती पूर्णा खां खिं खुं खेचरी तथा शं सिं सुं सप्तति दिव्या मंत्र सिद्धिं कुरु मे। इदं तु कुंजिका स्तोत्रं मंत्र जागर्ति हेतवे अभक्ते नैव दातव्यं गोप्तं रक्ष पार्वती। यस्तु कुंजिकया देवी हिनां सप्ततिं पठेत् न तस्य जायते सिद्धि रणनिरोधनं यथा। इति श्री रुद्रयामले गौरी तंत्रे श्री पार्वती संवादे कुंजिका सूत्रं समर्पयामि। बोलो माँ शेरावाली की जय, बोलो जगत जननी जगदम्बा की जय, बोलो महिषासुर मर्दनी की जय।